ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चसप्ततितमः पाठः प्रवृत्तः। पञ्चसप्ततितमे पाठे अस्माभिः तत्र कुमारी इति शब्दमादाय विमर्शः कृतः। तत्रापि विशिष्य कुमारी इति शब्दमादाय अस्माभिः अस्मिन् पाठे अपि विमर्शः कर्तव्यः वर्तते। तत्र गतपाठे तावत् तत्र कुमारी इति प्रथमाविभक्तेः एकवचने सोर्लोपः भवति इति अस्माभिः दृष्टं। तत्र द्विधा कुमारी शब्दस्य पुल्लिङ्गे सिद्धिः तु अस्माभिः कृता एव। तत्र क्विपा क्यचा आचार तत्र कुमारीम् इव इच्छति इति क्विपा आचार क्यचा च कुमारी इति शब्दः पुल्लिङ्गे सिद्धः भवति। तत्र विशेषः अस्माभिः द्विवचने प्रथमाविभक्तेः द्विवचनस्थः विशेषः कश्चन अस्माभिः दृश्यमानः वर्तते। तत्र इयङादेशः प्राप्तः भवति येन सूत्रेण तत् सूत्रम् अस्माभिः पठितं गतपाठे। तच्च अचिष्णुधातुभ्रुवां योर्यङुङौ इति भवति। अतः तत्र एतेन सूत्रेण कुमारी औ इत्यत्र द्विवचने तत्र इयङादेशे सति कुमार्यौ इति रूपं स्यात्। अचिष्णुधातुभ्रुवाम् इति सूत्रस्य अर्थः अस्माभिः दृष्टः। श्नुप्रत्ययान्तस्य इवर्णोवर्णान्तस्य धातोः भ्रू इत्यस्य च अङ्गस्य इयङौ स्तः अजादौ प्रत्यये परतः इति अचिष्णुधातु इत्यादि इति सूत्रस्य अर्थः अस्माभिः दृष्टः। ङिच्च इति सूत्रबलात् अन्तादेशः अयं भवति। सम्यक् प्रकृते एः स्थाने इयङ् भवति, नाम इकारस्य स्थाने इयङ् भवति, ओः अर्थात् उकारस्य स्थाने च तत्र उवङ् एव भवति स्थानसाम्यात् इति अस्माभिः तत्र विचारितं। परन्तु इयङादेशः कुमारी औ इत्यत्र नापेक्षितः इति कृत्वा तत्र अस्य इयङादेशस्य बाधनाय, नाम इयङादेशं प्रबाध्य तत्र यण् एव भवतु। वस्तुतः यणः अपवादः कः? इयङादेशः एवं किल, इको यण चेति यणः अपवादः इयङादेशः। परन्तु सर्वत्र न भवति। केषुचित् स्थलेषु एव यणं प्रबाध्य इयङादेशः प्रवर्तते। सम्यक् यत्र यणः इयङादेशः अपवादः न भवेत् तादृशस्थलस्य सङ्कलनम् अग्रिमसूत्रेण क्रियमाणं वर्तते। तच्च एरनेकाचो संयोगपूर्वस्य इति। अस्माभिः गते पाठे अस्य सूत्रस्य तत्र पदच्छेदः लक्षितः, पदच्छेदः कृतः। व्याख्यायां तत्र अस्य सूत्रस्य अर्थस्य कृते नाम तत्र पदेषु मिथः अन्वयविचारः, अनुवृत्त्या यानि पदानि स्वीकृतानि तेषां पदानां कथं तत्र सम्बन्धः एतत् सूत्रे विद्यमानपदैः सह भवति इति विचारः। किञ्च धातोः इत्यस्य आवर्तनम् अत्र क्रियते। धातोः इति वारद्वयम् अत्र पठ्यते। तेषां
तच्च षष्ठ्यन्तस्य वारद्वयं पठितस्य षष्ठ्यन्तस्य क्व क्व अन्वयः भवति इत्यादि अस्माभिः सर्वमपि गतपाठे दृष्टं। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कथयति तत्र एवमासन्। अन्तिमः द्वित्राः पङ्क्तिः पठामि। अवयवषष्ठ्यन्तकृतधातोः इत्येतत् असंयोगपूर्वस्य इत्यत्र संयोगांशे अन्वेति। धात्ववयवसंयोगः पूर्वः यस्मात् सः धात्ववयवसंयोगपूर्वः। तद्भिन्नः असंयोगपूर्वः तस्य इवर्णविशेषणम् इति। एतावत्पर्यन्तम् अस्माभिः पठितं वर्तते। इतः अग्रे अधुना अस्माभिः पठनीयं वर्तते। अयञ्च गतपाठः अस्माकं 75तमः पाठः आसीत्। अद्य तावत् तत्र 76तमः पाठः अथवा 67तः पाठः एषः अस्माकं क्रमे तत्र आरब्धः भवति। समीचीनं। तर्हि तत्र अग्रिमपाठे उच्यते, नाम अग्रिमपाठस्यास्य व्याख्यायाम् अग्रिमपङ्क्तेः पठनेन आरम्भः क्रियते। किं कथयति व्याख्याता पश्यन्तु। अङ्गस्य इत्यधिकृतं स्थानषष्ठ्यन्तधातुना विशेष्यते। धातोः इति वारद्वयं खलु पठितं। तत्र एकत्र तु अवयवषष्ठी वर्तते, अपरत्र स्थानषष्ठी वर्तते इति खलु अस्माभिः उक्तं। तर्हि तत्र अङ्गस्य इत्यस्य यस्य अनुवर्तनं भवति तत् केन सह अन्वयं भजते इति चेत् केन सह विशेष्यते। केन विशेष्यते इति चेत् तदेव अङ्गस्य इति अधिकारे खलु वर्तते इदमपि सूत्रम् एरनेकाचो इति। अतः तेन सह विशेष्यते इति। अत्र अङ्गं किं भविष्यति? धातुः भविष्यति। धातुरूपम् अङ्गम् अत्र अस्माभिः कर्तव्यं भविष्यति। तस्य अङ्गस्य धातोः इति भावः। एवं खलु कथयति तदन्तविधिः इति। इकारान्तस्य इति अर्थः अतः आगमिष्यति मूले तदन्तविधिम् आश्रित्य। यतः तत्र कीदृशस्य धातोः विषये उच्यमानं वर्तते? इकारान्तः यः धातुः वर्तते तस्य धातोः विषये उच्यमानं वर्तते। ततः कथयति इदानीम् अनेकाचः इत्युक्तं खलु। तस्य यद्यपि अस्माभिः सामान्येन विग्रहपूर्वम् उक्तः सामान्येन किं सम्यगेव उक्तः। अधुना व्याख्यात्रा उच्यमानः अस्ति विग्रहः, तदपि पश्यामः, तमपि पश्यामः। कथयति अनेकः अच् यस्य तस्य अनेकाचः। एवं खलु। एवं रीत्या अत्र बहुव्रीहिः वर्तते। कथयति अनेकाचः इति अङ्गान् वै। अनेकाचः इति इत्यस्य पदस्य अङ्गस्य इत्यस्मिन् पदे अन्वयः वर्तते, यस्य अनुवृत्तिः अस्माभिः स्वीकृता इति भावः। अनेकाचः अङ्गस्य इति अपि अर्थः अत्र लभ्यते इति भावः। सम्यक्। अग्रे कथयति अचिष्णुधातु भ्रुवां योर्यमम् इति इत्यतः अचि इत्यनुवर्तते। नाम तस्मात् सूत्रात् अचि इत्यस्य अनुवर्तनं भवति। समीचीनं। कथयति तथा च अङ्गाक्षिप्तस्य प्रत्ययस्य नैव तथा इति न, तच्च अङ्गाक्षिप्तस्य प्रत्ययस्य विशेषणम् इति। नाम अचि यद् अनुवर्तते तद् अङ्गस्य इति या अनुवृत्तिः आगता खलु, तेन प्रत्ययस्य आक्षेपः लभ्यते। अङ्गं कदा भवति अथवा किं भवति? यस्मात् प्रत्ययः विधीयते। एवं किल। अतः प्रकृते अत्रापि प्रत्ययस्य विशेषणं भवति। किम्? अचि इति। अस्तु। तदादिविधिः नाम प्रत्ययस्य विशेषणात् तदादिविधिः भवति। एवं खलु। कुतः तदादिविधिः? यतः अचि यद् अनुवृत्तिः अत्र लभ्यते। एवं खलु।
अचिष्णुधातु इत्यस्मात् यः अचि इति लभ्यते तत् सप्तम्यन्तं वर्तते। सप्तम्याः श्रवणकारणात् विशेष्य विशेषणयोः लब्धयोः तत्र नाम तदन्तविधिः न भवति, परन्तु तदन्तविधेः अपवादविधिः तत्र तदादिविधिः प्रवर्तते इति भावः। सम्यक्। तदाह नाम एतावन्तं समग्रं विचारं मनसि संस्थाप्य ग्रन्थकारः अस्माकं कृते च व्याख्याता अपि बोधितवान् अस्ति। ततः परमेव सूत्रार्थं कथयन्नस्ति। ग्रन्थकारः व्याख्याता च तत्र इङ्गितं कुर्वन्नस्ति। किं कथयति? धात्ववयवेत्यादिना। मूले पश्यन्तु। इदानीं यद्यपि एतावता सूत्रनिर्माणार्थं किं किम् अनुवृत्तं, कस्य क्व सम्बन्धः अस्ति इति सामान्येन श्रुतं। तत्र मध्ये कदाचित् सन्देहाः सम्भ्रमाः अपि स्युः, परन्तु यदि सूत्रार्थम् इदानीं वयं सूक्ष्मतया विचारयामः तदा पूर्णतया स्पष्टता भवति यत् किं किम् अत्र वक्तुम् इष्यमाणं वर्तते इति। समीचीनम्। अतः तत्र उच्यते मूलं पश्यन्तु। धात्ववयवसंयोगपूर्वः न भवति यः इवर्णः। समीचीनम्। कः इवर्णः? कीदृशः इवर्णः? धात्ववयवसंयोगपूर्वः न भवेत्। असंयोगपूर्वः इत्युक्तं खलु। तत्र धातोः इति अनुवृत्तिकारणात् धात्ववयवसंयोगपूर्वः न भवति यः इवर्णः इति अर्थः लब्धः भवति। एवं खलु। नाम तादृशः कस्मिंश्चित् अङ्गे तादृशः इवर्णः अपेक्षितः यस्मात् पूर्वं संयोगः न भवेत्। स च संयोगः धात्ववयवभूतः न भवेत्। कस्यचित् धातोः अवयवत्वेन सः संयोगः न स्यात्। एवं खलु। नाम तस्य धातोः अंशत्वेन, तस्य भागत्वेन अथवा तस्य अवयवत्वेन सः संयोगः न स्यात्। तस्मात् पूर्वं। कस्मात् पूर्वं? तस्मात् इवर्णात् पूर्वं, तस्मात् इकारात् पूर्वम्। एवं खलु। कथयति अग्रे, तदन्तः यः धातुः, नाम एतादृश इवर्णः यस्य धातोः अन्ते वर्तते, तदन्तः यः सः अन्ते यस्य सः तदन्तः, सः कः अन्ते इति चेत् इवर्णः। तादृशः इवर्णः यस्य अन्ते तदन्तः यः धातुः, नाम तादृशः धातुः तदन्तस्य अनेकाचः अङ्गस्य, तदन्तस्य अपि च तदन्तस्य कीदृशस्य? अनेकाचः। तस्मिन् अनेकः अच् स्यात्। अनेकाचः अङ्गस्य यण् स्यात् अजादौ प्रत्यये परे। नाम यण् भवति यदा अजादिः प्रत्ययः परतः भवति तदा। एवं खलु। इति सूत्रार्थः। अस्माभिः यत्र अस्य प्रवर्तना कर्तव्या वर्तते तद् उदाहरणम् अस्माकं पुरतः एव अस्ति। अग्रे कथयिष्यति। इति यण् कुमार्यौ, कुमारी औ इत्यत्र भवन्तः पश्यन्तु। वा न वा? कुमारी औ इत्यवस्थायां तत्र वयम् एतं सूत्रार्थं सङ्गमयामः। सूत्रार्थसङ्गतिवेलायां यत्र जिज्ञासा भवति अथवा शङ्का जायते तत्र सूक्ष्मतया चिन्तनञ्च कुर्मः। समीचीनम्। तर्हि किं कथयति पश्यन्तु। तत्र कुमारी औ इत्यत्र सूत्रार्थं मूलतः सूत्रार्थं पश्यन्तु। धात्ववयवसंयोगपूर्वः न भवति इवर्णः। अस्माभिः नाम अत्र कुमारी इत्यत्र यः ईकारः वर्तते सः एकस्य धातोः अन्ते वर्तते। नाम
कुमारी इति धातुः आसीत् खलु, सनाद्यन्ता धातवः इत्यनेन अस्माभिः तस्य धातुसंज्ञा विहिता। पश्चात् कर्तरि क्विप् विहितः, कर्तरि क्विपा पश्चात् तस्य प्रातिपदिकत्वं सिद्धं, परन्तु तस्मिन् प्रातिपदिके धातुः अपि अस्ति एव खलु। प्रातिपदिकप्राप्तेः पूर्वं कुमारी इति धातुः एव खलु आसीत्। यद्यपि ततोपि मूलावस्थायां तु कुमारी इति प्रातिपदिकमासीत् स्त्रीलिङ्गे, परन्तु कुमारीम् इव आचरन् कुमारी इति यद्रूपम् अस्माभिः साधितं, तत्र अस्माभिः प्रक्रियायां विस्तरेण दृष्टं यत् कुमारी इति तत्र तस्य आदौ धातुत्वं साधितं, तत्र अर्थविशेषः निवेशितः, ततः परं तस्य कुबन्तत्वात्, कर्तरिकुबन्तत्वात् पुनः प्रातिपदिकं साधितम्। अतः कुमारी इत्यत्र यः ईकारः वर्तते सः कस्यचित् धातोः प्रातिपदिकत्वं तु अस्ति एव, परन्तु ततः पूर्वं यद्धातुत्वम् आसीत् तदपि अत्र वर्तते एव। तस्मात् न तस्य नाम कस्यचित् नामधातोः अर्थात् सनादिधातोः अन्ते विद्यमानः ई वर्णः अत्र वर्तते। सम्यक्। ततः तत्र तन्नाम तत्र तस्मात् ई वर्णात् पूर्वं संयोगोऽपि नास्ति। पश्यन्तु, धात्ववयवसंयोगपूर्वः न भवति इत्युक्तम्। तस्मात् पूर्वं संयोगोऽपि नास्ति। अतः एषापि अपेक्षा पूर्तिं गता। अन्ते इवर्णोऽपि वर्तते खलु। अपि च इकारेण तत्र इकारे तपरकरणं नास्ति, अतः दीर्घस्यापि ग्रहणमत्र भविष्यति। अग्रे पश्यन्तु, तदन्तो यो धातुः, नाम तादृश इवर्णः यस्य अन्ते वर्तते, तादृशः यः धातुः अर्थात् कुमारी इति धातुः। सम्यक्। तदन्तस्य अनेकाचः, तदन्तस्य तस्य अन्ते विद्यमानस्य, परन्तु कीदृशस्य तदन्तस्य, अनेकाचः तदन्तस्य। वयं पश्यन्तः स्मः कुमारी इति अनेकाच वर्तते, तत्र उ आ इ इति त्रयः अचः वर्तन्ते। समीचीनम्। तदन्तस्य अनेकाचः, अङ्गस्य तद् अङ्गमपि वर्तते, यतः तस्मादेव अस्माभिः औ इति प्रत्ययः विहितः वर्तते। सम्यक्। अतः तस्य यण् स्यात् अजादौ प्रत्यये परे, तस्य यणादेशः भवति। अजादिप्रत्ययः यदा परतः भवति तदा। समीचीनम्। इति यण् एवं प्रकारेण प्रकृते यण् भवति। कुमारी औ कुमार्यौ इति रूपं सिद्धं भवति। तर्हि अत्र सूत्रार्थकरणवेलायाम् एवं भ्रमं मा प्राप्नुवन्तु। यदि कुमारी इति धातुः वर्तते तर्हि तस्मात् औ इति प्रत्ययः कुतः कृतः, सः तु प्रातिपदिकादेव भवति इति चेत् कुमारी इति प्रातिपदिकमेव, सत्यं। परन्तु सनाद्यन्तधातोः लब्धं प्रातिपदिकं वर्तते, ततः क्विप् प्रत्ययः कृतः, क्विप् कृतप्रत्ययः, अतः कृदन्तत्वात् अस्य धातोः प्रातिपदिकत्वं सम्पन्नं वर्तते इति भावः। समीचीनम्। नाम अस्य भूतपूर्वधातुत्वम् आश्रित्य अस्य सूत्रस्य प्रकृते तत्र प्रवृत्तिः क्रियते। यद्यपि कुमारी औ इत्यवस्थायां कुमारी इति प्रातिपदिकमेव, परन्तु भूतपूर्वगतिः का धातुगतिः या आसीत्, तां भूतपूर्वधातुगतिमाश्रित्य प्रकृते सूत्रस्य तत्र उपस्थापनं क्रियते। एतेन यण् तत्र विधीयते। सम्यक्। इति सूत्रार्थस्य संगतिः आदौ एव सरलता दृष्टया मया भवतां पुरतः अत्र उपस्थापिता। यद्यपि तत्र किमित्युच्यते चेत्
व्याख्यात्रा तु किञ्चित् इतोपि चिन्तनानि क्रियमाणानि वर्तन्ते, ततः परमेव सः यणः विषये कथयिष्यति। सम्यक्। कुमार्यौ इति रूपं सामान्येन अस्माभिः साधितं वर्तते। इदानीं व्याख्यां प्रविशामः। कथयति हरिं हरीन् इत्यादौ यणनिवृत्त्यर्थं धातोः इति अङ्गविशेषणम् इति। धातोः इति अङ्गविशेषणं नाम तत्र अङ्गस्य विशेषणं वर्तते खलु धातोः। अथवा अङ्गं विशेषणं यस्य सः धातुः तद् किमर्थं स्वीकृतं नाम धातोः इति कुतः स्वीकृतं तस्य विषये कथयन् अस्ति। अर्थात् हरिं हरीन् इत्यादौ यणनिवृत्त्यर्थं नाम यणः निवृत्तिः यथा स्यात् तदर्थम्। इदानीं हरि इति धातुः नास्ति, सः नामधातुत्वं न भजते, एवं खलु। अतः हरि हरिं हरिन् हरि अं हरि अस् इत्यादौ यदि धातुग्रहणं न क्रियेत सूत्रे तर्हि हरि अस् हरि अं हरि अस् इत्यादौ तत्र हरि इत्यत्र यः इकारः वर्तते तस्य स्थाने अपि यण स्यात्। हर्यं हर्यरीन् तत्र हर्यन् इति बहुवचने किमपि अनिष्टं रूपं स्यात्। तत्तु अनिष्टं रूपं नापेक्षितम्। अतः कथयति इत्यादौ यणनिवृत्त्यर्थं धातोः इति अङ्गविशेषणं प्रदत्तं वर्तते। कथयति अन्यथा प्रध्यम् इव, एवं खलु, प्रधी अं प्रध्यम् इव, प्रध्यम् इत्यादाविव नाम इत्यादिषु प्रयोगेषु पूर्वरूपादीन् बाधित्वा तत्र पूर्वरूपस्य बाधः भवति। यण स्यात् नाम यणः प्रवृत्तिः स्यात्। इगो यणचित्यस्य पूर्वरूपमिति यद्यपि अपवादः भवति परन्तु पूर्वरूपस्यापि अपवादः बाधः एरनेकाचो संयोगपूर्वस्य इत्यनेन सूत्रेण क्रियेत, एवं खलु। तदिदं तु नापेक्षितम्। अतः तत्र यणः अनपेक्षिता प्रवृत्तिः स्यात्, या तु नापेक्षिता। एतदर्थमेव धातुग्रहणं कृतं। प्रध्यम् इत्यत्रापि तथैव भवति। प्रध्यम् इति रूपं तु अस्माभिः अग्रे पठनीयं वर्तते, साधनीयं वर्तते। तत्र यण एव भवति, पूर्वरूपं न भवति इति अग्रे कथयति। धात्ववयवेति संयोगविशेषणस्य तु प्रयोजनम् उन्नीशब्दनिरूपणावसरे मूले एव स्फुटी भविष्यति इति। उक्तं खलु उपरि धात्ववयवसंयोग तत्र किं धात्ववयवसंयोगपूर्वः न भवति यः ईवर्णः इति खलु उक्तं। तस्य किं प्रयोजनं नाम सः संयोगः धातोः पूर्वं न स्यात्, धातुः एव सः संयोगः न स्यात् इति। तर्हि तस्य एतस्य वचनस्य प्रयोजनम् अस्माभिः अग्रे उन्नी शब्दः पठनीयः वर्तते। उन्नयति इति उन्नीः इति रूपम् अग्रे साधयिष्यते। तत्र उन्नी इति ईकारान्तः शब्दः वर्तते। अतः तस्य शब्दस्य निरूपणावसरे एव तत्र धात्ववयवत्वं नाम धात्ववयवसंयोगपूर्वः इति कुतः उक्तम् इति तत्र स्पष्टीभविष्यति। वयं तत्र विस्तरेण ज्ञास्यामः एव इति कृत्वा सद्यः तस्मिन् विषये मया अपि अत्र चर्चा न क्रियते। समीचीनम्। ततः कथयति परन्तु एतं विषयम् अग्रे स्मरिष्यामः अवश्यम्। अग्रिमे एव पुटे अस्माभिः उन्नीशब्दविषये विमर्शः कर्तव्यः वर्तते। अतः तत्र वयम् एतं विषयं स्मरिष्यामः अवश्यं। स्वयमेव व्याख्याता वदिष्यति च। तदा अत्र सूत्रे धात्ववयवसंयोगपूर्वः इति कुतः उक्तम् इति अस्यापि विषयस्य स्पष्टता भविष्यति। अग्रे कथयति
अनेकाचः असंयोगादित्वादेव सुवचम् कथयति अनेकाचः असंयोगात् इत्येव सुवचम् मूले किमुक्तमस्ति एह अनेकाचो संयोगपूर्वस्य इति स्वकीयम् अभिमतं कथयन् अस्ति अनेकाचः असंयोगात् एतावदेव यदि मूले उच्यते स्म एरनेकाचो संयोगात् एतावदेव यदि सूत्रं कथयति स्म तदापि सर्वम् अभीप्सितं सिद्ध्यति स्म पूर्वस्य इति वक्तव्यस्य अपेक्षा नास्ति एतावद् गौरवापेक्षया एकाचः असंयोगात् एतावदेव यदि सूत्रं क्रियते चेदपि प्रवर्तते चेदपि यथा तत्र इष्टः विधिः इष्टं विधानम् अत्र प्रवर्तते एव इति अस्य व्याख्यातुः अभिमतं वा अथवा उद्ग्रन्थात् इदं स्वीकृतं वर्तते वा इति तु द्रष्टव्यं सम्यक् अग्रे किं कथयति तत् पश्यन्तु योः इत्यनुवर्तते एवं खलु तत्तु पूर्वमुक्तमेव अग्रे पश्यन्तु धात्ववयवसंयोगात् परौ न भवतः यौ इवर्णो वर्णौ एताभ्यां परतः न भवतः कौ न भवतः इवर्णः उवर्णश्च तदन्तस्य इत्यर्थलाभः इति नाम तदन्तस्य इवर्णो वर्णौ न भवतः कुतः न भवतः तदेव धात्ववयवसंयोगपरौ न भवतः यौ इवर्णो वर्णौ तदन्तस्य इत्यर्थः तदन्तस्य तत्र यण् भवति यण् न भवति इति न वक्तव्यं यण् भवति इति सम्यक् यथा कुमार्यौ इत्यत्र वयम् एतानि सर्वाणि अपि निमित्तानि सामान्येन चर्चितवन्तः एव स्मः विशेषतया तु अधुना व्याख्याक्रमानुसारमपि दृश्यमानं वर्तते सम्यक् अग्रे कथयति ओः सुपि इति तु नियमार्थः ओः सुपि इति एकम् अग्रे सूत्रम् अस्माभिः पठिष्यते एवं किल तद् अस्मिन्नेव क्रमे उक्तं भवति नाम तत्र अचिष्णुधातुर्वाङ्योरिवङ्वङ्गो इत्यादि तदनन्तरम् एतद् एर्नेकाचो ततश्च ओः सुपि तेन किमुच्यते इतः साक्षात् अग्रिममेव सूत्रं तद् भवति धात्ववयवसंयोगपूर्वः न भवति यः उवर्णः तदन्तः यः धातुः तदन्तस्य अनेकाचः अङ्गस्य यण् स्यात् अचिसुपि इत्युच्यते तत्र उवर्णस्य अचिसुपि उवङादेशविषये विमर्शः क्रियमाणः वर्तते तर्हि तद्विषये कथयति इति तु नियमार्थः कथयति उवर्णस्य सुप्येव यणिति नाम उवर्णस्य सुपि एव नाम सुपरतः यदा भवति तदा एव यण् भवति इति एतादृशनियमकथनाय तत्र ओः सुपि इति सूत्रम् आरब्धं वर्तते तत्र एतस्य च विचारस्य अस्माकम् इतोपि विस्तरेण स्पष्टता तु तत्र ओः सुपि इति सूत्रं पठित्वा एव सम्प्राप्स्यते समीचीनम् अग्रे किं कथयति तत् पश्यामः अग्रे कथयति ततश्च उवर्णस्य सुप्येव यणिति ततश्च लुलुवतुः इत्यादौ अतिप्रसङ्गाभावः इत्यलं लुलुवतुः इत्यादिषु तत्र लुलुवतुः इत्यादौ अतिप्रसङ्गाभावः नाम तेषु तत्र यण् न भवति यतोहि सुपि परतः एव तत्र उवङादेशः उवर्णस्य भवति इति नियमार्थम् ओः सुपि इति सूत्रम् आरभ्यते समीचीनं तेन लुलुवुतुः इत्यादिषु लुलुवु अतुस् इत्यादिषु तत्र यः उकारः वर्तते तस्य यण् न भवति अपि तु उवङादेश एव भवति इति अलं नाम इति एतावता अत्र अस्य सूत्रस्य एतत् सूत्रसम्बद्धविचाराः ये सन्ति ते तत्र तैः अलं
एवं खलु। यतोहि विशेषं तु ओः सुपि इति वा अथवा लुलुवुतुः इति लुञ्छेदने इति धातुपठनवेलायां वा यदा साधयिष्यते तदा एव पूर्णतया तत्र स्पष्टता भविष्यति। सम्यक्। अग्रे कथयति पश्यन्तु, इति यणिति यण जातः तर्हि कुमार्यौ इति रूपं सम्पन्नं। कुमारी औ कुमार्यौ। बहुवचने कुमार्यः इति च रूपं वयं पश्यन्तः स्मः। समीचीनं। ततः कथयति, व्याख्याता कथयति, कुमार्यौ कुमार्यः इत्यत्र एरनेकाचः इति इयङ् अपवादः यण् इत्यर्थः इति। नाम अत्र इयङ् प्राप्तः भवति अचिष्णुधातुभ्रुवाङ्योर्यङ् इत्यनेन, परन्तु तम् इयङं प्रबाध्य एरनेकाचो इत्यनेन यण् प्रवर्तते इति भावः। एवं खलु। कुमार्यः कुमार्यौ कुमार्यः इति रूपद्वयम् अत्र यणा सिद्धं भवति। इदानीम् अग्रे किं कथयति व्याख्याता इति पश्यामः। ननु अन्तर्वर्तिसुपा अमा क्यजन्तस्य कुमारी शब्दस्य, एवं किल, क्यजन्ते कुमारीम् इच्छति, कुमारी क्यच, एवं खलु अलौकिकविग्रहः कृतः वा न वा। तर्हि तत्र सुब्धातुप्रातिपदिकयोः इत्यनेन सूत्रेण अस्माभिः इत्यस्य लुक् अपि कृतः, एवं किल। तत्र कथयति अन्तर्वर्तिसुपा अमा क्यजन्तस्य कुमारी शब्दस्य पदत्वात्, नाम कुमारी शब्दस्य पदत्वं भवति, एवं खलु। अग्रे कथयति इको सवर्णे शाकल्यस्य ह्रस्वश्च इति प्रकृतिभावः स्यात् कुमारी औ इत्यवस्थायाम् अथवा कुमारी अस्। इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रम् अस्माभिः पूर्वं पठितमेव वा न वा। अन्तर्वर्तिनीं विभक्तिम् आश्रित्य, नाम तदेव प्रत्ययलक्षणम् आश्रित्य तत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च इति एतेन सूत्रेण प्रकृतिभावः स्यात्। तत्र ह्रस्वोऽपि स्यात्, यद्यपि सः विकल्पविधिः, तथापि अत्र पक्षे कुमारी औ कुमारी अस् इति रूपद्वयमपि स्यात् इति भावः। प्रकृतिभावयुक्तं रूपद्वयमपि स्यात्, एवं खलु। कथयति अग्रे अल्लोपस्य स्थानिवद्भावे अपि तमाश्रित्य एव सः दुर्वारः। एवं खलु। तत्र क्यचः य अवशिष्टः खलु, तस्य अकारस्य अतोलोपः इत्यनेन लोपः कृतः खलु। लोप इत्याख्यः आदेशः कृतः खलु। सः आदेशः, सः लोपः अवत् स्यात्। तत्र स्थानिवद्भावं लोपः तत्र स्थानिवद्भावेन अधर्मं प्राप्नुयात् इति चेत्, स्थानिवद्भावेन अकारः लब्धः चेदपि तं स्थानिवद्भावेन प्राप्तम् अकारमाश्रित्य एव इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्य प्रवृत्तिः स्यात् इति उच्यते वा न वा। तर्हि प्रकृते अनिष्टमेव खलु रूपं, प्रकृतिभावयुक्तं रूपं पाक्षिकं कुमारी औ कुमारी अस् इति अनिष्टमेव रूपम्। अत्र तु यणेव अपेक्षितः। अतः कथयति तमाश्रित्य स दुर्वार एव, न सः वारयितुं न शक्यते, दुःशकः वारयितुं, दुर्वारः इति चेत् मैवं, नाम एतादृशी यदि शङ्का अथवा पक्षः भवता उपस्थाप्यमानः वर्तते तर्हि तन्न युज्यते, तथा न चिन्तनीयम्
कुतः कथयति? अग्रे नः के इति क्यचि नान्तस्य एव पदत्वनियमात् इति। नः के तत्र सुप्तिगन्तं पदं सिति च नः के स्वादिष्व सर्वनामस्थाने एवं खलु पदसंज्ञाविधायकानि सूत्राणि वर्तन्ते। तत्र नः के किं कथयति? न क्यजन्तस्य पदसंज्ञा यदि वक्तव्या एवं खलु नैव क्यचि परे क्यजन्तस्य इति न क्यचि परे नाम क्यच प्रत्यये परतः नकारान्तः यः शब्दः तस्य एव पदसंज्ञा भवति, अन्यस्य तु न भवति। प्रकृते क्यचि परतः यस्य अस्माभिः सर्वात्मना लोपः दृष्टः क्यचः पक्षे कुमारी शब्दे, तादृशक्यचि परतः किं कुमारी शब्दः नकारान्तः अस्ति वा इति चेत् नास्ति। अतः तत्र नकारान्तत्वाभावात् क्यचि परतः च नकारान्तस्य एव पदत्वं भवति इति नियमितत्वात् नः के इति सूत्रेण प्रकृते पदसंज्ञा एव न प्राप्नोति भोः। पदसंज्ञा एव यदि न प्राप्नोति तर्हि अत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च इति चिन्तनस्य वैयर्थ्यं नाम चिन्तनं सम्यक् चिन्तनं युज्यते, परन्तु तत् प्राप्नोति इति नास्ति, सः अपसिद्धान्तः इति अत्र व्याख्यात्र। यद्यपि मूले अयं विषयः न चर्चितः तथापि एतद्विचारसम्बद्धाः विचाराः अथवा सम्बद्धानि सूत्राणि पूर्वम् अस्माभिः पठितानि वर्तन्ते। अतः विचारस्यास्य अवगमनाय क्लेशो न स्यात् इति चिन्तयामि। समीचीनं। ततः तत्र मूले पश्यन्तु, हे कुमारी इति अस्ति, सम्बोधनं वर्तते कुमारी इति पुल्लिङ्गे विद्यमानस्य शब्दस्य। तत्र कथयति न तस्य रूपस्य सिद्धिः कथं कर्तव्या इति चेत् अत्र अम्बार्थनद्योर्हरस्वः इत्यनेन सूत्रेण, यतः नदीसंज्ञा अस्ति एव खलु, अम्बार्थनद्योः, अतः प्रकृते तेन ह्रस्वः भवति हे कुमारी सु, तदनन्तरम् एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सूत्रेण तस्य सोः लोपः भवति इति भावः। समीचीनम्। ततः अग्रे किं कथयति व्याख्याता पश्यन्तु। अमिषसि चेति मूले पश्यन्तु, यत्र इङ्गितं कृतवान् एषः, अमिषसि च कुमार्यं कुमार्यः इति अम्परतः भवति कथयति, तदेव कथयति। अमि पूर्वरूपं शसि पूर्वसवर्णं च बाधित्वा इयङि प्राप्ते, यथा इयङ् यणः अपवादः भवति, इको यणचि इत्यनेन विहितस्य यणः अपवादः भवति इयं, तद्वत् पूर्वरूपम् अमि पूर्वम् इत्यनेन यत् पूर्वरूपम् आरभ्यते तस्यापि अपवादः भवति। किञ्च पूर्वसवर्णस्यापि अपवादः भवति, परन्तु प्रकृते पूर्वरूपं नाम द्वितीयविभक्तेः एकवचने बहुवचने च पूर्वरूपं पूर्वसवर्णदीर्घं च प्रबाध्य प्रवृत्तः वर्तते यः इयङ्, तम् इयङमपि प्रबाध्य एरनेकाचो संयोगपूर्वस्य इति सूत्रेण अत्र यण् प्रवर्तते इति भावः। तदेव कथयति इयङि प्राप्ते तदपवादे एरनेकाचः इति यणि अमि कुमार्यम् इति।
यण् भवति अमि अमि अम् प्रत्यये परतः द्विवचनस्य द्वितीयाविभक्तेः एकवचने कुमारी अम् इत्यत्र यण् भवति कुमार्य अम् कुमार्यम् इति रूपं सिद्धं भवति। शशि कुमार्यः इति रूपं। शशि अपि नाम शस् तस्य अस् इति अवशिष्यते तत्रापि कुमार्यः इति कुमारी अस् यण् कुमार्यः इति रूपं सिद्धं भवति। तर्हि शशि परतः कुमारी अस् कुमार्यस् इत्यवस्थायां तस्मात् छसोनः पुंसि इति इत्यनेन सकारस्य नकारः न स्यात् वा इति जिज्ञासा जायते खलु। तत्र कथयति तस्मात् छसः इति नत्वं तु न, एतेन सूत्रेण नत्वं तु न भवति। कथयति कुतः कृतपूर्वसवर्णदीर्घात् परत्वाभावात्। अत्र यः सकारः वर्तते सः कृतपूर्वसवर्णदीर्घात् वर्णात् परतः वर्तते वा? यथा राम अस् रामास् इत्यत्र आ इत्यतः सवर्णदीर्घवर्णात् परतः भवति न खलु। अत्र तु यण् जातः, यणः परतः अयं यणविधानानन्तरम् अथवा ययोः वर्णयोः यण् जातः वर्तते तस्मात् परतः अयं सकारः वर्तते, सवर्णदीर्घात् परतः तु नास्ति वा न वा। अतः प्रकृते तत्र तस्मात् छसो नः पुंसि इत्यनेन सकारस्य नकारः न भवति इति भावः। अग्रे कथयति तथा च बहुश्रेयसी शब्दापेक्षया बहुश्रेयसी इति यः शब्दः वर्तते शब्दापेक्षया अमिशसोरेव रूपे विशेषः इति भावः इति। एवं खलु अमिशसि इत्यत्र एव रूपे विशेषः अस्ति, अन्यत्र तु रूपसाम्यं वर्तते इति भावः। अतः कुमार्यं कुमार्यौ कुमार्यः इति द्वितीया। सम्बोधने तु अस्माभिः साधितमेव हे कुमारी हे कुमार्यौ हे कुमार्यः इति। ततः तृतीया कुमार्या इति रूपं। तद् मूले यद्यपि न दत्तं, मूले चतुर्थ्याः पञ्चम्याः षष्ठ्याः अपि च अन्यानि च रूपाणि दत्तानि वर्तन्ते। तृतीया विभक्तेः एकवचने कुमार्या, कुमारी टा एरनेकाचो इत्यनेन यण् भवति कुमारी आ कुमार्या इति रूपं सिद्धं भवति। सम्यक्। ततश्च द्विवचने कुमारीभ्यां बहुवचने कुमारीभिः इति रूपं बोध्यं। सम्यक्। चतुर्थी विभक्तेः एकवचनस्य रूपं दत्तम् अस्ति मूले कुमार्यै। तत्र कुमारी ए इति भवति। कुमारी ए इत्यवस्थायां तत्र आण्नद्याः इत्यनेन आडागमः भवति। कुमारी आ ए तयोः वृद्धिः भवति। आटश्च कुमारी ऐ तदनन्तरं यण् कुमार्ये कुमार्य ऐ कुमार्यै इति रूपं सिद्धं भवति। सम्यक्। तथा च कुमार्याः कुमार्ये इति चतुर्थी विभक्तेः एकवचनं, द्विवचने कुमारीभ्यां बहुवचने कुमारीभिः क्षन्तव्यः कुमारीभ्यः इति रूपं। पञ्चमी विभक्तेः एकवचनस्य रूपं दत्तमस्ति कुमार्याः। कुमारी अस् आणनद्याः आडागमः कुमारी आ अस् तत्र वृद्धिः कुमारी आस् यण् कुमार्यास् सस्य ऋत्वे विसर्गे सति कुमार्याः इति रूपं सिद्धं भवति। द्विवचने पञ्चमी द्विवचने कुमारीभ्यां बहुवचने कुमारीभ्यः इति रूपं सिद्धं भवति। षष्ठी एकवचने यथा पञ्चमी एकवचने साधितं कुमार्याः तद्वत् षष्ठी विभक्तेः एकवचने कुमार्याः इति रूपम् अपि ज्ञेयं। सम्यक्। द्विवचने कुमारी ओस् कुमार्योस् सस्य ऋत्वे विसर्गे सति कुमार्योः इति रूपं भवति। षष्ठी बहुवचनस्य रूपं मूले दत्तम् अस्ति कुमारीणां।
सम्यक् कुमारी आम् ह्रस्वनद्यापनोट् इत्यनेन नुट् कुमारी नाम् अणत्वं कुमारीणाम् इति रूपं सिद्धं भवति। सप्तमीविभक्तेः एकवचनस्य रूपं दत्तमस्ति कुमार्याम् इति। तत्र कुमारी आम् इत्यवस्थायां क्षन्तव्यः कुमारी ङि इत्यवस्थायां ङेनां नद्यां नीभ्यः इत्यनेन ङि स्थाने आम् तस्य आडागमः वृद्धिः कुमारी आम् यण् भवति कुमार्याम् इति रूपं सिद्धं भवति। द्विवचने कुमार्योः बहुवचने कुमारीषु इत्येवं रीत्या कुमारी इति पुल्लिङ्गे विद्यमानस्य ईकारान्तस्य अन्यानि अपि इमानि रूपाणि सिद्धानि भवन्ति। एवं किल। ततः प्रकृते अग्रे इदानीं कः विचारः अस्ति आरभ्यमाणः ग्रन्थकारेण तद्विषये अपि पश्यामः। व्याख्याता कथयति प्रधीरिति। मूले प्रधीशब्दविषये आरम्भः कृतः वर्तते। साक्षात् प्रयोगः एव लिखितः वर्तते प्रधीः इति। तत्र कथयति प्रध्यायतीति प्रधीः इति। प्रधीशब्दः कथं सिद्ध्यति तस्य रूपसिद्धिः उच्यमाना वर्तते। पुल्लिङ्गे एव अयं शब्दः। पूर्वं तावत् अस्य प्रधीशब्दस्य तत्र मूले स्मरणं कृतम् अस्ति। बहुशेयसि इत्यत्र तत्र प्रधिशब्दवत् रूपं भवति इति उक्तम्। एवं किल। तत्र नैव वातप्रमी इत्यत्र उक्तं। तत्र व्यापोः किद्वे च तदनन्तरं वातप्रम्यं वातप्रम्यः वातप्रम्यी सप्तमी विभक्तेः एकवचने किं रूपं वातप्रम्यी तत्र उक्तम् एरनेकाचः इति वक्ष्यमाणः यण् प्रधिवत् रूपाणि भवन्ति इति। सः प्रधिशब्दः अधुना अत्र पठ्यमानः वर्तते। आदौ तस्य सिद्धिः अस्ति उच्यमाना। नाम कथं प्रधिशब्दः सिद्ध्यति अत्र प्रकृतिप्रत्ययः कः मूलतः इति चेत् कथयति प्रध्यायतीति प्रधीः अग्रे कथयति। नाम अत्र प्र उपसर्गः स्वीकर्तव्यः। कथयति ध्यायतेः सम्प्रसारणं च नाम प्र उपसर्गपूर्वकः ध्यै चिन्तायाम् इति धातुः। ध्यायतेः इति सूत्रे ष्टिपानिर्देशः कृतः वर्तते। वस्तुतः धातुः कः अत्र ध्यै ऐकारान्तः धातुः अत्र भवति। सम्यक्। अतः ध्यायतेः सम्प्रसारणं च इति यद्वर्तते वचनं वार्तिकम् इति क्विप्। एतेन क्विप् भवति। प्रध्यै क्विप् कथयति यकारस्य सम्प्रसारणम् इकारः। ध्यै इति धातौ यः यकारः वर्तते तस्य यकारस्य स्थाने ह्रस्वः इवर्णः सम्प्रसारणरूपः अत्र विधीयते इति भावः। सम्यक्। अतः प्र ध इ ऐ का स्थितिः जाता प्र ध इ ऐ यतः य स्थाने इ इति सम्प्रसारणम् अत्र जातम्। इज्ञणः सम्प्रसारणम् इति नियमः। सम्प्रसारणं तु वार्तिकेन एव कृतं। केन ध्यायतेः सम्प्रसारणं च इत्यनेन एव। सम्यक्। किञ्च अत्र एतेनैव वार्तिकेन क्विवपि कृतः वर्तते इत्यपि ज्ञेयम्। सम्यक्। ततः कथयति सम्प्रसारणात् चेति पूर्वरूपम् अर्थात् ऐ क्षन्तव्यः इ ऐ इति एतौ स्तः खलु मध्ये तयोः द्वयोः अपि स्थाने
पूर्वरूपं भवति, नाम इ इत्यस्य एव रूपं भवति। का स्थितिः जाता? प्राध इ क्विप्, प्राधि क्विप् इति आगतम्। अग्रे कथयति हलः इति दीर्घः। हलः इत्यनेन सूत्रेण तत्र धि इत्यत्र यः इकारः वर्तते तस्य स्थाने दीर्घः ईकारः विधीयते। प्रधि क्विप्। क्विपः सर्वलोपः भवति। वेरप्रक्तस्य इत्यनेन वकारस्यापि लोपः भवति। ततः तत्र प्रधि इति शब्दः सिद्धः भवति। तदेव कथयति अग्रे कृदन्तत्वेन प्रातिपदिकत्वात् सुबुत्पत्तिः। प्रधि इति क्विप् प्रत्ययान्तः। क्विप् प्रत्ययश्च कृत्। कृत् चेत् कृदन्तत्वम् अस्य शब्दस्य सिद्धं भवति। कृदन्तत्वं चेत् तर्हि कृतद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वम् अस्य सिद्धं भवति। प्रातिपदिकत्वं सिद्धं चेत् तर्हि प्रातिपदिकत्वात् प्रकृते सुपः उत्पत्तिः भवति इति। प्रधि सु। समीचीनम्। कथयति अङ्यन्तत्वान्न सुलोपः। प्रधिशब्दः अस्माभिः अधुनैव साधितः। तत्र अन्ते ङी इति अथवा तदेव स्त्रीप्रत्ययाः ये सन्ति ङी ङी ङीष्, तेषु यः कोऽपि अत्र नास्ति, अतः सोर्लोपः अपि अत्र न भवति। सुः तथैव तिष्ठति। यथा लक्ष्मीः अतिलक्ष्मीः इति रूपं यथा साधितं तद्वत्। सम्यक्। अग्रे उक्तम् अजादौ सर्वत्र। अजादिप्रत्ययः यः परतः यः वर्तते तत्र सर्वत्रापि एरनेकाचः इति यणेव। एरनेकाचो संयोगपूर्वस्य इत्यनेन यण एव भवति इति। प्रथमा विभक्तिः प्रधीः प्रध्यौ प्रध्यः कुमार्यौ कुमार्यः इति वत्। सम्बोधने तत्र ह्रस्वः न भवति। तत्र कथयति व्याख्यातारं पश्यन्तु अस्त्रीत्वाम् अधिकार्यन्। एवं खलु प्रधिशब्दः स्त्रीप्रत्ययान्तः नास्ति इति कृत्वा स्त्रीलिङ्गे अपि नास्ति, विग्रहवेलायामपि तत्र स्त्रीलिङ्गं नास्ति, येन वयं प्रथमलिङ्गग्रहणं चेति वार्तिकमादाय प्रकृतेनधिकार्यं कर्तुं शक्नुयाम। बहुशयसि इति इत्यत्र यथा कृतं तथापि अत्र नास्ति, अतः नदिकार्यं न भवति। सम्यक्। अतः सम्बोधने अपि हे प्रधीः इति, नाम अम्बार्थनद्योर्ह्रस्वः इति ह्रस्वत्वं न प्रवर्तते। ह्रस्वत्वं न प्रवर्तते चेत् तत्र एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन सोर्लोपः अपि सम्बुद्धिभूतस्य सोर्लोपोऽपि न भवति। एवं खलु। अतः हे प्रधी सु सस्य ऋत्वविसर्गे सति हे प्रधीः इति रूपं सिद्धं भवति। द्विवचने हे प्रध्यौ, बहुवचने हे प्रथ्यः इति एतद्रूपद्वयम् अवगन्तव्यम्। द्वितीया विभक्तेः एकवचने प्रध्यम्। एवं खलु एरनेकाचो इत्यनेन यण भवति। प्रधि प्रध्यं। द्विवचने प्रध्यौ, बहुवचने प्रध्यः यण भवति उभयत्रापि। तृतीया विभक्तेः एकवचने पश्यन्तु प्रध्या प्रधि टा तस्य आ इति अवशिष्यते। एरनेकाचो इत्यनेन यण प्रध्या इति भवति। नाम अत्र तदेव इयङादेशं प्रबाध्य अयं यण एरनेकाचो इत्यनेन जायमानः वर्तते इति भावः। द्विवचने प्रधिभ्यां, बहुवचने प्रधिभ्यः। तृतीया बहुवचने प्रधिभिः। चतुर्थी विभक्तेः एकवचने प्रध्ये। प्रकृते नदीसंज्ञाश्रितं कार्यं न भवति। एवं खलु। कुमारी शब्दमादाय तु कुमार्यै इति साधितं, परन्तु प्रकृते प्रध्यै इति न भविष्यति, यतः नदीसंज्ञा नास्ति, यतः आडागमः अपि न भवति। अतः प्रध्ये इति रूपमेव तत्र यणसामान्येन भवति। प्रध्ये द्विवचने प्रधिभ्यां, बहुवचने प्रधिभिः। सम्यक्। तदनन्तरं कस्याः विभक्तेः क्रमः? पञ्चम्याः विभक्तेः क्रमः। प्रध्यः एकवचने, प्रधिभ्यां द्विवचने, प्रधिभ्यः बहुवचने,
षष्ठीविभक्तेः एकवचने प्रध्यः इत्येव रूपं। व्याख्यात्रा प्रध्योः इति षष्ठीद्विवचनस्य सप्तमीद्विवचनस्य च रूपं दत्तं वर्तते। क्रमः अस्माकं षष्ठीद्विवचनस्य वर्तते। प्रधि ओस् यणं भवति, प्रध्योस् सस्य ऋत्वे विसर्गे सति प्रध्योः इति रूपं लभ्यते। समीचीनं। ततः सप्तमीविभक्तेः एकवचने प्रद्धि इति रूपं भवति। वातप्रम्मि अपि स्मरन्तु अत्र प्रद्धि। अत्र नदीसंज्ञैव नास्ति, तर्हि आडागमः एव न भवति ङेः, अतः यण् भवति एरनेकाचो इत्यनेन। प्रधि इ प्रधि इ स्थाने य प्रध् य इ प्रद्धि इति रूपं भवति इति। सम्यक्। इति ध्यायतेः सम्प्रसारणं च इति क्विपः पक्षे इदं रूपं सिद्धम्। सम्यक्। अग्रे कथयति प्रकारान्तरेणापि प्रधिशब्दः सिद्धः भवति। यथा कुमारीशब्दः अस्माभिः द्विधा साधितः, तद्वत् प्रकृते अपि प्रधिशब्दः प्रकारान्तरेण साध्यमानः वर्तते। तत्र कथयति प्रकृष्टाधीर्यस्य सः इति विग्रहे तु धीशब्दस्य नित्यस्त्रीत्वात्, धीशब्दः स्त्रीलिङ्गे वर्तते, एवं रीत्या यदि विग्रहं वयं कुर्मः नित्यस्त्रीलिङ्गत्वं भजते। एवं खलु। तत्र प्रकृष्टाधीः यस्य सः, तत्र प्रकृष्टार्थे प्र इति उपसर्गः स्वीक्रियते, प्र इति प्रादिः स्वीक्रियते। तर्हि प्रकृष्टाधीर्यस्य सः प्रधि इति यः शब्दः सिद्धः भवति बहुव्रीहौ, तत्र धीशब्दः यः तस्य नित्यस्त्रीलिङ्गत्वम् अस्ति इति कृत्वा प्रथमलिङ्गग्रहणं च इत्यनेन नदीत्वान् नदीकार्यं, यूस्त्रियाख्यौ नदी इत्यत्र प्रथमलिङ्गग्रहणं च इति यदुक्तं तन्नियमानुसारेण प्रकृते नदीकार्यं भवति। नाम व्युत्पत्तिभेदेन नदीकार्यम् अस्ति अत्र नदीसंज्ञाम् आश्रित्य, व्युत्पत्तिभेदेनैव च नदीसंज्ञा अपि अत्र भवति इति भावः। एवं खलु। कथयति अङ्यन्तत्वान्न सुलोपः। आम्, प्रधिशब्दः एवं रीत्या प्रधिशब्दस्य सिद्धौ सः शब्दः नित्यस्त्रीलिङ्गः अस्ति अङ्गीक्रियते, परन्तु तस्य अन्ते ङी प्रत्ययः नास्ति इति तत्र अवगन्तव्यम्। सम्यक्। तत्र तदेव तत्रापि ध्यैचिन्तायाम् इत्यनेन क्विप् प्रत्ययः एव क्रियते, परन्तु सः शब्दः रूढ्या नित्यस्त्रीलिङ्गे लब्धः वर्तते। केचन शब्दाः तादृशाः अपि स्त्रीलिङ्गे वर्तमानाः वर्तन्ते, ये शब्दाः सन्ति स्त्रीलिङ्गे, परन्तु तत्र स्त्रीप्रत्ययः ङीप् ङीष् ङीन् न भवति, प्रत्ययान्तरमेव भवति। यथा लक्ष्मी इत्यत्र दृष्टं खलु। लक्ष्मी इति शब्दे ङीप् ङीष् ङीन् वा इति नास्ति, तत्र औणादिकी व्यवस्था वर्तते। एवं धी इति शब्दः अपि तदेव ध्य इति धातोः क्विपि सम्प्रसारणादिकं कृत्वा सिद्ध्यति स्वतन्त्रः धी शब्दः अपि, परन्तु सः नित्यस्त्रीलिङ्गे वर्तते। पूर्वं तु येन विधिना अस्माभिः ध्यायतेः सम्प्रसारणं च इत्यनेन प्रध्यायति इति प्रधीः इति कृत्वा यः शब्दः साधितः सः पुल्लिङ्गे वर्तते, परन्तु स्वतन्त्रः धी इति शब्दः स्त्रीलिङ्गे नित्यस्त्रीलिङ्गे वर्तते इति अयं भेदः अत्र वर्तते। सम्यक्। अतः तत्र कथयति अङ्यन्तत्वान्न सुलोपः, नाम प्रकृते ङी प्रत्ययान्तः एव अयं धीशब्दः नास्ति, स्त्रीलिङ्गे अस्ति इति अङ्गीक्रियते, परन्तु ङी प्रत्ययान्त एव अयं शब्दः नास्ति इति कृत्वा प्रकृते स्वोर्लोपः न भवति इति। एवं खलु। अतः प्रथमाविभक्तेः एकवचने एतद्व्युत्पत्तिपक्षे तत्र प्रधी इत्येव रूपं भवति इति भावः।
सम्यक्। इतः अग्रे एतद्व्युत्पत्तिपक्षे अस्य कथं रूपाणि भवन्ति तद् विषये वयम् अग्रिमे पाठे विचारयिष्यामः। अद्यतनपाठे तावत् एतावानेव विषयः अत्र अस्माभिः पठितः, अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य षट्सप्ततितमः पाठः अथवा षट्सप्ततः पाठः अस्माकं क्रमे सम्पन्नः। नमः सर्वेभ्यः श्रोतृभ्यः।